ॐ क्रां क्रीं क्रौं सः भौमाय नमः। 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 ॐ क्रां क्रीं क्रौं सः भौमाय नमः।
ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः।
ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ क्रां क्रीं